नमस्कारः। अभिज्ञान शाकुन्तलस्य अस्यां कक्षायां भवतां सर्वेषां हार्दम् अभिनन्दनं स्वागतम्। गतदिने वयम् अभिज्ञान शाकुन्तलस्य रचयितुः महाकवि कालिदासस्य जीवनपरिचयं रचनापरिचयं च पठितवन्तः। अद्य आरभ्य वयम् अभिज्ञान शाकुन्तलस्य प्रारम्भं कुर्मः। प्रारम्भे एव प्रथमाङ्कः अस्ति। यथा वयं सर्वे जानीमः, गतदिने पठितवन्तः, अभिज्ञान शाकुन्तले आहत्य 7 अङ्काः सन्ति। तेषु प्रथमः अङ्कः इदानीं प्रारभ्यते। प्रथमाङ्कस्य नाम अस्ति आश्रम प्रवेशः। राजा दुष्यन्तः मृगयां कुर्वन् ऋषेः महर्षेः कण्वस्य आश्रमं प्रविशति। एतस्यैव वर्णनम् अत्र विस्तृतरूपेण अस्ति। अतः अस्य अङ्कस्य नाम आश्रम प्रवेशः इति अस्ति। सर्वप्रथमं कस्यापि ग्रन्थस्य प्रारम्भे मङ्गलाचरणं भवति। कस्यापि काव्यस्य प्रारम्भेपि मङ्गलाचरणं भवति। अत्र अभिज्ञानशाकुन्तलम् अपि एकं काव्यम्, एकं नाटकम् अस्ति। अतः अत्रापि मङ्गलाचरणं विधीयते। मङ्गलाचरणं किमर्थं क्रियते इति प्रश्ने सति अत्र उत्तरं भवितुमर्हति पवित्र परम्परायाः पालनार्थम् इत्युक्ते अस्माकं भारतीय संस्कृतेः काचित् एषा पवित्र परम्परा वर्तते। यत् किमपि कार्यं कुर्मः ततः पूर्वं मङ्गलाचरणम् अवश्यं कुर्मः। कस्याश्चित् सभायाः प्रारम्भं कुर्मः तत्रापि मङ्गलाचरणं भवति। कस्यापि कार्यस्य प्रारम्भं कुर्मः, लेखनकार्यस्य, भाषणकार्यस्य, है न, कस्यापि रचनायाः प्रारम्भं कुर्मः तत्र मङ्गलाचरणं विधीयते। एषा अस्माकं पवित्र परम्परा वर्तते। अस्याः एव परम्परायाः पालनार्थं मङ्गलाचरणं विधीयते। शिष्टाचार पालनार्थम् इत्युक्ते यदि किमपि वयं कुर्मः तदर्थं तस्मात् पूर्वं वयम् अस्माकं ये ज्येष्ठाः सन्ति, अस्माकं ये देवाः सन्ति, दिव्याः सन्ति, है न, ताश्च वयम् अवश्यं स्मरामः। एषः अस्माकं शिष्टाचारः वर्तते। एतस्यैव शिष्टाचारस्य परिपालनार्थं मङ्गलाचरणं विधीयते। निर्विघ्न समाप्त्यर्थं मङ्गलाचरणं क्रियते। अर्थात् नाटकस्य लेखनकार्यस्य निर्विघ्न समाप्तिः, नाटकस्य मञ्चस्य निर्विघ्न समाप्तिः भवेत्, नाटकस्य अध्ययनस्य निर्विघ्नेन भवेत्। एतदर्थं निर्विघ्न समाप्त्यर्थं वयं मङ्गलाचरणं कुर्मः। नास्तिकतायाः परिहारार्थं ईश्वरे यस्य आस्था अस्ति सः आस्तिकः, यस्य ईश्वरे आस्था नास्ति स नास्तिकः। यदि वयं मङ्गलाचरणं कुर्मः तर्हि मङ्गलाचरणे कस्यचित् देवस्य स्मरणं तु अवश्यमेव भवति। तर्हि देवस्य स्मरणं कुर्मः इत्युक्ते वयम् आस्तिकाः। तर्हि मङ्गलाचरणेन नास्तिकतायाः परिहारो भवति। अतः मङ्गलाचरणम् अवश्यं कर्तव्यम्। उक्तं च ग्रन्थादौ ग्रन्थमध्ये ग्रन्थान्ते च मंगलमाचरणीयम्। ग्रंथ के प्रारंभ में, ग्रंथ के मध्य में और ग्रंथ के अंत में मंगलाचरण अवश्य करना चाहिए इति। मंगलाचरण विषय अत्र नाटके काचित् भिन्न परंपरा वर्तते। संस्कृत नाट्य जगति मंगलाचरणम् इत्यस्य स्थाने नांदी इति पदस्य प्रयोगः भवति। नाट्य जगत में मंगलाचरण नहीं बोलते हैं, बल्कि
नांदी शब्द का प्रयोग करते हैं। कस्यापि नाटकस्य मंचस्य मंचनात् पूर्वं यद् भवति मंगलाचरणं तत् मंगलाचरणस्य स्थाने अत्र नाम परिवर्तनम् अस्ति। अत्र नांदी इति उच्यते, कार्यं तदेव भवति। देवानां स्मरणम् एव भवति, अत्रापि ज्येष्ठानां स्मरणम् एव अत्र भवति, किन्तु मंगलाचरणम् इति न उच्यते, अत्र नांदी इति पदस्य प्रयोगः भवति। अतः अभिज्ञान शाकुन्तलेपि आदौ नांदी एव भवति। किं भवति नांदी, है ना? अत्र नांदी पदस्य को अर्थः इति प्रश्नानाम् उत्तरम् अत्र दीयते। नांदी पदस्य व्युत्पत्तिः अस्ति नन्दन्ति देवा अत्र इति नांदी इत्युक्ते यस्मिन् यत् पद्यं श्रुत्वा देवाः नन्दन्ति, अथवा कवेः यत् श्लोकं यत् पद्यं श्रुत्वा देवाः आनन्दिताः भवन्ति, नन्दन्ति, प्रसन्नाः भवन्ति, सा नांदी इति उच्यते। नाट्य प्रदीपे नांदी विषये उक्तम् अस्ति नन्दन्ति काव्यानि कवीन्द्रवर्गाः कुशीलवा पारिषदाश्च सन्तः यस्मादलं सज्जन सिन्धुहंसी तस्मादियं सा कथितेह नंदी, है ना? इत्युक्ते नन्दन्ति काव्यानि कवीन्द्रवर्गाः, है ना? काव्य कवीन्द्र वर्ग, कुशीलव अर्थात अभिनेतारः, पारिषदाश्च सन्तः और अच्छे सज्जन सहृदय जो पारिषद हैं अर्थात सभासद हैं, वे सब नंदंती बहुत प्रसन्नता को प्राप्त होते हैं। और सज्जन सिंधु हंसी, जिस कारण से सज्जन रूपी सिंधु में हंस की तरह ये सब आनंद को प्राप्त होते हैं, अतः सा नांदी इति कथिता, इसलिए इसको यहां पर नांदी ऐसा कहा गया है। पुनश्च साहित्य दर्पणे भी नांदी विषय उक्तम अस्ति। किं भवति नांदी इति आचार्य विश्वनाथ वदति साहित्य दर्पणे आशीर्वचन संयुक्ता स्तुतिर्यस्मात् प्रयुज्यते देवद्विज नृपादीनां तस्मान्नांदीति संगीता। देव द्विज नृपादीनां स्तुतिः, है ना? अर्थात देव, द्विज अर्थात ब्राह्मण, नृप अर्थात राजादि, देव ब्राह्मण राजादि श्रेष्ठ व्यक्तियों की स्तुति कैसी? आशीर्वचन संयुक्ता, आशीर्वचन से युक्त स्तुति, यस्मात् प्रयुज्यते, जिस कारण से प्रयोग की जाती है, तस्मात् नांदीति संगीता, इस कारण से इसको नांदी कहा जाता है, क्योंकि इस नांदी में देवों का, ब्राह्मणों का, श्रेष्ठ राजाओं को स्मरण किया जाता है, उनके आशीर्वादात्मक वचनों को ग्रहण किया जाता है, इसलिए इसको नांदी कहते हैं। अस्तु, इदानीं वयम् अभिज्ञान शाकुन्तलं प्रविशामः। तत्र नांदी का वर्तते? तर्हि अत्र नांदी अस्ति, एतत् पद्यम् अस्ति नांदी रूपेण स्रग्धरा छन्दसि एतत् पद्यं वर्तते, यत्र त्रिवारं यतिः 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 अस्ति, एकस्मिन् चरणे त्रिवारम् अत्र यतिः अस्ति, स्रग्धरा छन्दः अत्र वर्तते। उच्चारणं कुर्मः। एकवारम् अहं वदामि, अनन्तरं भवन्तः अनुसरन्तु। या सृष्टिः सृष्टुराद्या वहति विधुतं याह वीर्या च होत्री ये द्वे कालं विधत्तः श्रुति विषय गुणा या स्थिता व्याप्य विश्वम् या माहुः सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। पुनः एकवारं। या सृष्टिः सृष्टुराद्या वहति विधिहुतं याह वीर्या च होत्री ये द्वे कालं विधत्तः
श्रुति विषय गुणा या स्थिता व्याप्य विश्वम यामाहुः सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः इति। अत्र एकवारं पदच्छेदं पश्यामः, अनन्तरम् अन्वयं पश्यामः। या सृष्टिः सृष्टुः आद्या वहति विधिहुतं या हविः या च होत्री ये द्वे कालं विधत्तः श्रुति विषय गुणा या स्थिता व्याप्य विश्वम याम आहुः सर्वबीज प्रकृतिरिति प्रकृतिः सर्वबीज प्रकृतिः याम आहुः सर्वबीज प्रकृतिः इति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः अत्र पश्यन्तु सावधानेन प्रपन्नः तनुभिः अवतु अत्र अवतु आगच्छति अवतु वह ताभिः अष्टाभिः ईशः एवं। अन्वयं पश्यामः। या सृष्टुः आद्या सृष्टिः या इत्युक्ते या शिवस्य जलरूपा मूर्ति अस्ति सा सृष्टुः विधातुः है ना आद्या प्रथमा सृष्टिः नाम रचना वर्तते। विधातुः आद्या सृष्टिः जलम अस्ति इत्युक्ते जलरूपा मूर्तिः या शिवस्य वर्तते सा अत्र उक्ता अस्ति। या इत्युक्ते अग्निरूपा या मूर्ति विधिहुतं विधिपूर्वकं तत्र यत्र विधिपूर्वकं यस्य हवनं कृतं हव्यसामग्री हविः हव्यसामग्रीं वहति नयति देवानां पार्श्वे अस्माकं विधिहुतं हविः वहति इतः देवानां पार्श्वे नयति। कः नयति तर्हि या इत्युक्ते अग्निरूपा अग्निः भवति सा नयति। तर्हि अत्र शिवस्य अग्निरूपा मूर्ति स्मृता। या च होत्री पुनश्च यजमान होत्री इत्युक्ते हवनकर्ता या च होत्री पुनश्च या यजमान रूपा शिवस्य मूर्ति ये द्वे और वो जो दोनों मूर्तियां जो कालम विधत्ते काल को करती हैं काल को बनाती हैं दिन रात आदि का विभाजन करती हैं। कौन सी दो मूर्तियां हैं वो सूर्य रूपी मूर्ति और चंद्र रूप मूर्ति। ऐसे ये द्वे और वो दोनों मूर्तियां जो कालम विधत्तः काल को करती हैं ऐसे चंद्र रूप और सूर्य रूप शिवस्य मूर्ति है। श्रुति विषय गुणा या विश्वं व्याप्य स्थिता। श्रुति इत्युक्ते श्रवणेन्द्रिय श्रवणेन्द्रियस्य विषयः किं शब्दः शब्दः एव गुणः अस्ति यस्य सः किम् आकाशः। तर्हि श्रुति विषय गुणा आकाशः है ना या आकाश रूपा मूर्ति विश्वं व्याप्य स्थिता संपूर्ण विश्व में व्याप्त होकर के जो स्थित है ऐसी आकाश रूपी मूर्ति। याम आहु जिसको कहते हैं क्या कहते हैं सर्वबीज प्रकृति। अरे पृथ्वी तो सभी प्रकार के बीज की प्रकृति है ऐसी जिसको कहते हैं। किसको कहते हैं पृथ्वी को कहते हैं। तो ऐसी पृथ्वी रूपी भगवान शिव की मूर्ति यया प्राणिनः प्राणवन्तः और जिसके द्वारा प्राणी प्राणवान है ऐसा कहा जाता है। किसके वायु के कारण। तो यया
अर्थात जिस वायु रूपी मूर्ति से प्राणिनाः प्राणी जो है वो प्राण रूप कहे जाते हैं, ऐसे ताभिः प्रत्यक्षाभिः अष्टाभिः तनुभिः प्रपन्ना, इस प्रकार से प्रत्यक्ष 8 प्रकार की, कौन कौन सी? जल, अग्नि, यजमान, सूर्य, चंद्र, आकाश, पृथ्वी, वायु एवं अष्ट संख्यकाभिः तनुभिः मूर्तिभिः प्रपन्नाः प्राप्तः ईशः भगवान शिवः वह युष्माकं अवतु नाम रक्षतु। अर्थात इन 8 रूप जो हमारे सामने प्रत्यक्ष हैं, इन 8 रूपों में भगवान शिव नजर आते हैं सब जगह। ये सब भगवान शिव की मूर्तियां हैं। ऐसी 8 प्रकार की मूर्तियों से युक्त जो भगवान शिव हैं, वे भगवान शिव आप सबकी रक्षा करें इति भावना अत्र महाकवि कालिदासस्य अस्ति। आशीर्वादात्मकं मंगलाचरणम् अस्ति, है ना। अत्र आशीर्वादात्मकं कथ्यं वर्तते, ईशः वह अवतु, भगवान तुम्हारी रक्षा करे, आशीर्वादः अस्ति। अतः आशीर्वादात्मकं मंगलाचरणम् एतत् वर्तते। पुनः एकवारम् अस्य मंगलाचरणस्य सम्यक्तया प्रतिपादनं वयम् अत्र कर्तुं शक्नुमः। या सृष्टुः आद्या सृष्टिः जलरूपा शिवमूर्तिः, या विधिहुतं हविः वहति, जो विधि पूर्वक हवन की गई हव्य सामग्री को ले जाती है, कौन? अग्नि रूपा शिवतनुः शिवमूर्तिः इति। या च होत्री, और जो हवन करने वाली है अर्थात यजमान रूपा शिवमूर्ति। ये द्वे कालम विधत्तः, और जो 2 कालों को करते हैं, इसे सूर्य और चंद्रमा रूपी शिवतनुः, है ना। शिवतनु शिव मूर्ति जो सूर्य रूप भी है और चंद्र रूप भी है। श्रुति विषय गुणा या विश्वम व्याप्य स्थिता, और श्रुति विषय गुण, श्रवणेन्द्रिय के विषय का गुण है आकाश। ऐसे आकाश रूप में जो संपूर्ण विश्व में व्याप्त है आकाश के रूप में, ऐसी आकाश रूपा शिवमूर्ति। याम सर्वबीज प्रकृति इति आहु, जिसको संपूर्ण बीज का मूल कहा जाता है, ऐसी पृथ्वी रूपा शिवमूर्ति, पृथ्वी रूप शिवमूर्ति। यया प्राणिनाः प्राणवन्तः, और जिसके द्वारा समस्त प्राणी प्राणों से युक्त हैं, ऐसा कहा जाता है वायु रूपा शिवमूर्ति। ताभिः प्रत्यक्ष गोचरी भूताभिः अष्ट संख्यकाभिः, ताभिः उन प्रत्यक्ष गोचरी भूताभिः, प्रत्यक्ष दिखाई देने वाली इस जल, अग्नि, यजमान, सूर्य, चंद्र, आकाश, पृथ्वी और वायु रूपाभिः अष्ट संख्यकाभिः तनुभिः युक्तः प्रपन्नः नाम सहितः शिवः युष्मान् सरदयान् सभासदः अवतु, अर्थात रक्षतु, आप सबकी रक्षा करें इति अत्र भावना वर्तते। अत्र विशिष्टम् अस्ति, विशेषः अस्मिन् विषये वयं ज्ञातुं शक्नुमः। सर्वप्रथमम् अत्र छन्दः कः अस्ति? अत्र छन्दः अस्ति स्रग्धरा छन्दो वर्तते। स्रग्धरा छन्दसः लक्षणम् अस्ति मृग्नैर्यानां त्रयेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम् इति। इत्युक्ते मृग्नैर्यानं, मगण रगण, मृग्नैर, है ना, मृग्नै भगण पुनश्च नगण, यानां त्रयेण पुनः यगण यगण यगण, एवं आहत्य अत्र सप्तगणाः सन्ति। मृग्न, मरभन,
है ना, मगण रगण भगण नगण, पुनः यगण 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 एवं सप्त गणाः सन्ति। पुनः त्रिमुनियति युता, मुनि इत्युक्ते सप्त, त्रिमुनि त्रिवारम् अत्र सप्त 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 संख्यानन्तरं विरामो अस्ति, यतिः अस्ति, अतः त्रिमुनि यति युता श्रद्धरा कीर्तितेयम् इत्युक्ते श्रद्धरा भवति। अलङ्कारः अत्र अनुप्रासः अस्ति। कथम् अनुप्रासः? वर्णसाम्यम् अनुप्रासः, यत्र वर्णानां साम्यता भवति तत्र अनुप्रासो भवति। पश्यतु अत्र या सृष्टिः सृष्टुराद्या स्र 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 सकारस्य रकारस्य अत्र साम्यं वर्तते। वहति विधिहुतं वह वह इत्य अत्र वर्णसाम्यं वर्तते। पुनः प्राणिनः प्राणवन्तः इत्यादि प्रायः अत्र वर्तते। एवं अनुप्रासः अलङ्कारो अत्र वर्तते। समासोक्तिः अपि अत्र वर्तते। एकवारं यदि वयं ध्यानेन पश्यामः अत्र तर्हि अष्टाभिः तनुभिः प्रपन्नः शिवः, तर्हि अत्र शिवः नायकः अस्ति। अष्टाभिः तनुभिः इति नायिका वर्तते, अष्टविध नायिकाः भवति खलु। तो अष्टाभिः तनुभिः प्रपन्नः एवं अष्टविध नायिकाभिः सहितः नायकः अत्र वर्णितः अस्ति। अस्मिन् नाटके वर्णितम् अस्ति। तादृशः धीरोदात्तः दुष्यन्तः अत्र नायकः अस्ति इति समासोक्त्यलङ्कारेण ज्ञायते। पुनः साभिप्रायो परिकरालङ्कारो भवति। अत्र ये अत्र विशेषणानि यानि यानि विशेषणानि सन्ति तानि सर्वाणि प्रयोजनसहितानि सन्ति, अतः परिकरा अलङ्कारोऽपि अत्र वर्तते। शृङ्गाररसः अत्र वक्तुं शक्नुमः, यतोहि शिवमूर्तिभिः प्रपन्नः विविध अष्टविध मूर्तिभिः युक्तः शिवः, तद्वदेव अष्टविध नायिकाभिः युक्तः नायकः। अत्र नायक नायिकयोः वर्णनम् अत्र अस्ति, है न। अतः अत्र शृङ्गाररसः ध्वन्यते इत्यपि वयं वक्तुं शक्नुमः। एवं अत्र अद्य वयम् अभिज्ञानशाकुन्तलस्य नान्दीं पठितवन्तः, है न, नान्दी विषये ज्ञातवन्तः। अत्र कः रसः कः अलङ्कारः अस्ति, कथम् अस्य अर्थः भवति, पुनश्च अत्र कस्य स्मरणम् अभवत् इति विषये वयं ज्ञातवन्तः। अद्य एतावदेव। पुनः श्वः कक्षायाम् अग्रे नाटकस्य प्रारम्भं प्रस्तावनापूर्वकं करिष्यामः। तावत्पर्यन्तं सर्वे सम्यक्तया पठन्तु, सर्वे सम्यक्तया मङ्गलाचरणं स्मरन्तु इति उक्त्वा विरमामि। नमस्कारः।